विश्रुवं ब्रह्मण कोशोऽसि मे दया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना पूर्वाणा चिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियावह लोमशाम् पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशो जनेषां स्वाहा श्रेयान्वस्यतो सा स्वाहा तन्त्वा भग प्रविशा स्वाहा समा भग प्रविश स्वाहा तस्मिन् सहस्रशाके दिवसाहं त्वयि वृजे स्वाहा यथा प्रवतायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः सातरायन्तु सर्वतः स्वाहा प्रतिवेशो हि प्रमापाहि प्रमापद्यस्व भूर्भुवस्तुवरिति वा एतास्तिस्रो व्याहृतयः तासामुहस्मैता चतुर्थी माहाचमस्य प्रवेदयते महर्षि तद्ब्रह्मा स आत्मा अन्यान्यन्या देवताः भूरिति वा अयं लोकः भुवयत्यन्तरिक्षम् सुवर्यसौ लोकः महैत्यादित्यः आदित्येन वा सर्वे लोकाहीयन्ते भूरिति वा अग्निः भुवैति वायुः भुवैत्यादित्यः महैति चन्द्रमाः सामानि सुवरिति यजोगंषि महैति ब्रह्म ब्रह्मणावाह सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुवैत्यपानः